अथ कवच प्रारम्भ ॐ नमः गुरुदत्तं दत्तदेवं जगद्गुरुं निष्कलं निर्गुणं वन्दे दत्तात्रेय नमोऽस्तु ते सुरेशेर्वन्दितं देवं तैलोक्यलोकवन्दितम् हरिहरात्मबोवन्द्यं दत्तात्रेय नमोऽस्तु ते ब्रह्मलोकेषु भूतेषु शङ्खचक्रगदाधरम् पाणिपात्रधरं देवम् दत्तात्रेय नमोऽस्तु ते निर्मलं रक्तवर्णं च सुन्दरं स्वाङ्गशोभितम् सुलोचनं विशालाक्षम् श्रीदत्तात्रेय नमोऽस्तु ते विभूतिशोभितं देहम् आर्केयुरराजितम् अनन्याकरुणाकारम् दत्तात्रेय नमोऽस्तु ते विभूतियुक्तभालं च जटामुकुटमण्डितम् सुदीप्तो कुण्डलोकर्णे दत्तात्रेय नमोऽस्तु ते वदनं देवं भक्तिमुक्तिप्रदायकम् त्वां नमामि जगत्रातं दत्तात्रेय नमोऽस्तु ते राजराजं महाराजं कार्तवीर्यवराप्रदम् सुभद्रं भद्रकल्याणं दत्तात्रेय नमोऽस्तु ते अनु सुयोदराजातम् अत्रिमुनेसमोद्भवं योगिभिर्ज्ञेयं दत्तात्रेय नमोऽस्तु ते दिगम्बरं तनु ब्रह्मचर्यव्रते स्थितं भिक्षुं च दण्डिनं चैव दत्तात्रेय ते कदा योगे कदा भोगेर्बालीलाभिशोभितं दर्शनरत्नपङ्क्तिं च दत्तात्रेय नोऽस्तु ते भूतबाधाभयन्माद ग्रहपीडाविनाशकम् दारिद्र्य व्यसनं हारम् दत्तात्रेय नमोऽस्तु ते चतुर्दशा मृगो जन्म मार्गशीर्षे यस्य तारकं वन्दे दत्तात्रेय नमोऽस्तु ते रक्तोत्पलदलपादम् सर्वीप्रकाशकम् वन्दितं योगिभि सर्वे दत्तात्रेयणमोऽस्तु ते द्याडिनं साक्षिणं देवं गतिर्मोक्षप्रदायकम् आत्मभुवं वरं कृष्णम् दत्तात्रेयणमोऽस्तु ते भ्रूकृप्तेर्मधुरेर्वाक्ये दत्तात्रेयस्तुती परम् साक्षाद्व्यक्तं स्वयं ब्रह्म दत्तात्रेयनस्तुते प्राणिनां सर्वजन्तूनां कर्मपाशप्रबञ्जकं दत्तात्रेयस्तुतिस्तोत्रं सर्वकार्यप्रदायकम् अपुत्रो लभते पुत्रम् धन धान्य समंवितम् राजमाने भवे लक्ष्मी अप्राप्तं लभते क्षणतः त्रिसंध्याम् जपमानस्य दत्तात्रये स्तुति तस्य रोग भयम् नास्ति दीर्घायुर् विजय भवे उष्माण्डोडाकिनी अक्षर पीशाचो ब्रह्मराक्षस स्तोत्रश्रवणमात्रेण नश्यन्ति नात्र एक श्लोकानां एकविंशतिश्लोकानां यसहस्र पठे नर प्रयता प्रातरुत्थाय साक्षादेवं सपश्यति साक्षाद् इति श्रीदत्तात्रेयकवचसम्पूर्णं शुभं भवतु श्रीदत्तात्रे अर्पन् नमस्तु श्रीदत्तात्रेयमहाराजकी च